मातृभक्तः माधवः। कस्मिंश्चित् ग्रामे एका विधवा महिला अवसत्। यदा तस्याः पुत्रः माधवः 5 वर्षीयः एवासीत्, तस्याः पतिः हृदयगति अवरोधेन दिवङ्गतः। माधवः मातृभक्तः अतीव सुशीलः पुत्रः चासीत्। पितुः मृत्योः पश्चात् माधवस्य माता अतीव कष्टपूर्णं जीवनम् अयापयत्। तस्याः आजीविकायाः किमपि साधनं नासीत्, यतः तस्याः पतिः कस्मिन् अपि सर्वकारक्षेत्रे कार्यं नैव करोत्। एवं समीपवर्तिषु गृहेषु कार्यं कृत्वा अतीव काठिन्येन सा सपरिवारं पालयति स्म। माधवः विद्यालयं गच्छति स्म, अतः तस्य अध्ययनार्थम् अपि धनस्य आवश्यकता आसीत्। माता स्वपुत्रस्य शिक्षां प्रति अतीव सावधाना आसीत्। एकस्मिन् दिने माता अस्वस्था जाता। विद्यालयात् आगत्य मातुः शय्यायाः समीपे एकाम् अन्यां तिष्ठन्तीं महिलां दृष्ट्वा माधवः चिन्तितः अभवत्। पुत्रं चिन्तितं दृष्ट्वा माता तम् अकथयत् यत् सा ज्वरेण पीडिता अस्ति, नास्ति कापि चिन्तार्था। वैद्यस्य औषधेन सा शीघ्रमेव स्वस्था भविष्यति इति। ततः शीघ्रमेव पुत्रेण वैद्यमहोदयः आहूतः। मात्रे औषधं दत्त्वा सः अगच्छत्। औषधम् अजायाः दुग्धेन सहैव खादितव्यमासीत्। कथम् अजायाः दुग्धस्य प्रबन्धः क्रियताम्? एषा आसीत् घोरसमस्या। माधवस्य विद्यालयस्य मार्गे एकः कल्लु नामकः पशुहन्ता अवसत्। तस्य पार्श्वे 4 अजाः आसन्। तस्य समीपं गत्वा माधवः दुग्धं दातुं प्रार्थयत्। सः दुग्धं दातुं तत्परः अभवत्, किन्तु प्रत्यार्पणाय तस्य अजाभ्यः वनात् तृणभोजनस्य प्रबन्धः कर्तव्यः इति आसीत् तस्य पणः। अयं पणः माधवेन स्वीकृतः। एवं प्रातःकाले विद्यालयगमनात् पूर्वं दुग्धमानीय सः मात्रे औषधम् अयच्छत्। विद्यालयात् प्रत्यागत्य सः मातरं सेवत्। सायंकाले सः अजाभ्यः वनात् तृणभोजनम् आनयत्। एवं तस्य सेवाशुश्रूषया 3 एव दिवसेषु माता स्वस्था अभवत्। स्वपुत्रस्य सेवाभावनया माता अतीव सन्तुष्टा अभवत्। सा स्वपुत्रम् अवदत्, पुत्र, तव सेवाशुश्रूषया अधुनाहं पूर्णतः स्वस्थमास्मि। अधुना त्वं स्वाध्यायनं प्रति सावधानः भव। निश्चयेन उच्चशिक्षां प्राप्य त्वं महान् पुरुषः भविष्यसि, महत्पदं च प्राप्यसि इति। मातुः आशीर्वादेन स्वपरिश्रमेण च मातृभक्तः अयं बालकः स्वशिक्षां समाप्य न्यायाधीशस्य पदम् अलङ्कृतवान्। मातुः आशीर्वादः कदापि निष्फलः न भवति इति सत्यमेव।